वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। गतकक्षायाम् अस्माभिः यद्यद् अधीतं तस्य अहं संक्षेपेण आवर्तनं करोमि। दिलीपः रघुवंशीयः राजा, तस्य पुत्रप्राप्तिः नास्ति, सः पुत्रवान् नास्ति इति कृत्वा तस्य मनसि महान् खेदः वर्तते। किं करणीयम् इति विचिन्त्य सः अधुना वसिष्ठाश्रमं प्रति गच्छन् वर्तते। किन्तु सः एकाकी नास्ति, तस्य धर्मपत्नी, तस्याः नामनिर्देशः अस्माभिः दृष्टः। तस्याः नाम आसीत् सुदक्षिणा। नाम बहूनां नामानि यथा भवन्ति तथा तेषाम् आचरणं न भवति। कस्याश्चित् नाम शान्ता भवति, शान्ताबाई, किन्तु सा कदापि शान्ता न भवति। भवति न वा? गंगाधरः कश्चित् नाम, अथवा बहूनि तादृशानि नामानि, नामवत् तेषाम् आचरणं न भवति। किन्तु अस्य विशेषः, अस्याः सुदक्षिणायाः विशेषः, यथा दक्षिणा नाम निपुणा, कौशल्ययुक्ता, तादृशी एषा राज्ञी आसीत्। कस्मिन् वंशे जाता उच्यते तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा। मगधवंशे जाता एषा सुदक्षिणा इति। यथा दक्षिणा अध्वरस्य पत्नी उच्यते, दक्षिणां विना यज्ञः अपूर्णः, यज्ञम् अपूर्णं सर्वदा एव, तद्वत् सुदक्षिणा विना राजा दिलीपः अपूर्णः इति अभिप्रायः। इति कृत्वा तस्य नामनि सार्थता प्रदर्शिता। अयं राजा अपि अनया सुदक्षिणया एवं च पृथिव्या सह स्वात्मानं कलत्रवन्तम् अमन्यत। He considered himself as कलत्रवान्, पत्नीवान् अथवा भार्यावान्। तस्मात् एषा सुदक्षिणा आसीत् खलु इति एका, तथा च राज्यलक्ष्मी अपरा। तेन सह कलत्रवान् मेने, स्वात्मानं कलत्रवान् मेने इति उक्तवान्। यद्यपि महति अवरोधे सति अपि, यद्यपि even though there were many other queens, but because of Sudakshina and Rajya Lakshmi, he considered himself as Kalatravan iti artha. तथा अग्रिमे श्लोके एवं उक्तं 33rd मध्ये, तस्य आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलंबितफलैः कालं सह निनाय मनोरथैः। सह कालं निनाय, he spent his time desiring son in Sudakshina. That way that shloka is. So we have already seen, so without losing our time we will move to next shloka. He just spent his time desiring son. That way it was. Now what he did, let's see. संतानार्थाय विधये स्वभुजादवतारिता तेन दूरजगतो गुर्वी, क्षम्यतां, गुर्वी इति गुरस्व शब्दः। तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे। क्रियापदमस्तु अस्ति निचिक्षिपे। निचिक्षिपे नाम क्षिप्तं कृतम अथवा सौंप देना, ऐसा अर्थ। अवतारिता इति अर्थ किम, what would be the English meaning? He gave
That Throwing, ship is throwing? No. it is throwing actually, but in positive way. He just gave his Rajya Karbhar to Sachivas that way. Hmm? हाँ तेन किं सः दिलीपः राजा दिलीपः किं किं किम् इच्छितवान् किं कृतवान् तस्य वर्णनम् अत्र अस्ति किम् एकदम सरलभाषया वदामि सः सन्तानार्थाय सन्तानार्थाय सन्तान एव अर्थः सन्तानार्थः सन्तानप्राप्तये सन्तानप्राप्तये सः किं कृतवान् विधये अनुष्ठितम् अनुष्ठानं कर्तुं व्रतवैकल्यादि कर्तुं सः किं कृतवान् स्वभुजात् अवतारिता स्वभुजा नाम स्वबाहोः भारम् अथवा धूः इति शब्दः आगमिष्यति धूः धूः नाम किं भारम् भारम् अवतारिता धूः इति शब्दः स्त्रीलिङ्गी इति कृत्वा अत्र अवतारिता इति शब्दः उपयुक्तः धूः कस्य धूः जगतः धूः जगतः भारं प्रजापालन रूपी भारः यह राजा वहति तं भारं सः अवतारितवान ही जस्ट अवतार के लिए अभी क्या बोलेंगे इंग्लिश शब्द he just gave off that way we can say but gave off shabd looks like little bit negative avatarita let's see what Kale translates Avinashi, you are muted. ओ क्षम्यताम् पुनः वदामि तेन तेन दिलीपेन संतानार्थाय नाम संतानप्राप्तये पुत्रप्राप्तये विधये विधये नाम अनुष्ठानं कर्तुं टू परफॉर्म रिलीजियस राइट्स व्हाट ही डिड स्वभुजात फ्रॉम हिज आर्म व्हाट ही डिड अवतारिता जगतः गुर्वी धूः जगतः गुर्वी धूः अवतारिता he withdrew the heavy task of governing the world jagatah gurvi dhuhu means gurvi means mahati dhuhu means bharah we can say okay where he उच्यते सचिवेषु निचिक्षिपे निक्षिप्ता अवरोपिता अथवा स्थापिता he asked them to run his kingdom until they perform righteous what religious rites and until they get a son till that okay now regarding this Mallinath says तेन तेन नाम दिलीपेन सह राजा दिलीपः किं कृतवान् तेन किं कृतं सन्तानः अर्थः अर्थः नाम अत्र प्रयोजनम् अस्ति सन्तानः एव अर्थः नाम प्रयोजनं यस्य सः सन्तानार्थः तं सन्तानार्थाय तस्मै सन्तानार्थाय सन्तानप्राप्तये किं कृतवान् विधये विधये नाम अनुष्ठानाय व्रतादि अनुष्ठानाय सः संन्यस्तवान् इति अर्थः न संन्यस्तवान् किन्तु किंचित कालं सः राज्यादिकं त्यक्तवान् राज्यकारभारं सः न पालितवान् अथवा सः मन्त्रेषु अथवा सचिवेषु राज्यकारभारं निहितवान् इति अर्थः स्वभुजाद् अवतारिता अवतारिता अवरोपिता किं
जगतः जगतः नाम सम्पूर्णस्य लोकस्य गुर्वी गुर्वी नाम महति, तैः ट्रान्स्लेशन् न दत्तम् अथवा अपरः शब्दः न दत्तः। धूः इत्यस्य अर्थः उच्यते भारः, सचिवेषु निचिक्षिपे, सचिवेषु निहितः, भारः निहितः, धूः निहिता इति कुर्मः। अत्र स्पष्टता अस्ति, सरलम् अस्ति। He wanted to perform righteous action to get son. That's how he just give up his all duties to perform yajna. So see, he not just give up his duties, but because he wanted to perform higher duties, that's how he gave up his Rajya Karvar, etc. So we should not think we also can do similar things, right? एक काम करने के लिए दूसरा काम छोड़ना पड़ रहा है, लेकिन दूसरा वाला काम यदि हायर है तो पहला वाला छोड़ सकते हैं, है ना? ठीक है, अगला वाला। देन व्हाट ही डिड, अथाभ्यर्च विधातारम प्रयतौ पुत्र काम्यया तौ दंपती वशिष्ठस्य गुरोर्जग्मतुराश्रमम्। गुरोः आश्रमं जग्मतुः, जगाम जग्मतुः जग्मुः। गम गच्छति धातु भवन्तः जानन्ति एव। गच्छति गच्छतः इति द्विवचनं, तस्य लिट् लकारे जग्मतुः नाम गतवन्तौ इति अर्थः भवति। कौ गतवन्तौ, तौ गतवन्तौ, तौ कौ उच्यते तौ दंपती, दंपती नाम पति पत्नी, जाया पत्नी इति तस्य अर्थः भवति। प्रयतौ, प्रयतौ नाम पुत्र काम्यया प्रयतौ, पुनः तत्र द्विवचनम् अस्ति। कुत्र जग्मतुः, आश्रमं जग्मतुः। कस्य आश्रमं जग्मतुः, गुरोः आश्रमं। गुरोः नाम किं, वशिष्ठस्य गुरोः आश्रमं जग्मतुः, अथवा गुरोः वशिष्ठस्य आश्रमं जग्मतुः। सरलमस्ति सर्वम्। अथ, अथ शब्दः आगतः, अथ नाम अनन्तरम्। अनन्तरं नाम किम्, आफ्टर् गिविंग अप हिज ऑल ड्यूटीज टू सचिवस, मिनिस्टर्स, then what he did, what they both did, अभ्यर्च पूजां कृत्वा, अभ्यर्च अर्चनां कृत्वा। कस्य अर्चनां कृत्वा, विधातारं, विधाता इति शब्दः, विधाता नाम ब्रह्म, विधातारम इति द्वितीया विभक्ति एकवचनमस्ति। विधातारं ब्रह्मदेवम् अथवा प्रजापतिम् अभ्यर्च, प्रार्थनां कृत्वा अथवा अर्चनां कृत्वा, पूजनं कृत्वा। पुत्रकाम्यया प्रयतौ, कस्मात् ते प्रयतौ, राज्यतः। पुत्रकाम्यया, they wanted putra, now they have used the word putra. Why not kanya, kanya काम्यया? यतोहि एकः राजा तस्य राज्यकारभारं पालयितुम् अपरः एव यदि पुत्र तत्र वर्तते, तस्य पुत्रः यदि अस्ति, सः पुत्रः अग्रिमः राजा भवति इति तस्मिन् काले भवति स्म। अद्यत्वे लोकशाही आगता, तत्र तु पिता तस्य राज्यं पुत्राय ददाति स्म इति कृत्वा पुत्र एव राज्यपालनं करोति स्म, न तु कन्या इति कृत्वा अत्र पुत्रकाम्यया इति शब्दः प्रयुक्तः। यतोहि वंशवृद्धिः अपि पुत्रेण भवति इति उच्यते स्म खलु, इति कृत्वा पुत्रकाम्यया प्रयतौ। याति नाम गच्छति, पुनः प्रकर्षेण याति, प्रयाति इति शब्दः भवति, किन्तु अत्र क्तप्रत्ययान्तरूपं कृतं प्रयतः, तत्र प्रयतः प्रयतौ प्रयताः इति रूपं भवति। अत्र एकाकिनः गतः खलु, सः पत्न्या सह गतः इति कृत्वा सः च पत्नी च प्रयतौ, उभावपि प्रयतौ। पुनः उच्यते तौ, तौ दंपति, पति पत्नी, पत्नी पत्नी नदी नद्यौ, पति पत्न्यौ
इति तस्य अर्थः कर्तुं शक्यते। ओके, वसिष्ठस्य गुरोः आश्रमं जग्मतुः, अग्रिमं तु सरलमस्ति। इदं पश्यामः अधुना कालेवर्यः किं वदति। अथ प्रयतौ तौ दम्पती पुत्रकाम्यया विधातारम् अभ्यर्च्य गुरोः वसिष्ठस्य आश्रमं जग्मतुः। विधातारम् अभ्यर्च्य इति उभयता स्वीकर्तुं शक्यते। प्रथमं विधातारम् अभ्यर्च्य पुत्रकाम्यया प्रयतौ, अथवा पुत्रकाम्यया विधातारम् अभ्यर्च्य। बोथ वी कैन टेक, आइदर वी कैन से he performed or he just did he worshipped vidhata, then because of putra kamya ichha they went towards ashrama. Or second way, putra kamya vidhataram abhyarcha, he performed or he worshipped vidhata to get putra prapti, to get son. That way also we can put, both way we can say. Okay, now what Mallinatha says. अथ नाम धुरो अवतारानन्तरं, नाम भारावतारानन्तरं, भारस्य यदा अवतारणं कृतं तद् अनन्तरं पुत्रकाम्यया आत्मनः पुत्र इच्छया स्वस्य मम पुत्रः भवेत् इति काम्यया। काम्यच्च इति पुत्र शब्दात् काम्यच् प्रत्ययः भवति। नाम तत्र पुत्रकाम्यः इति शब्दः यदि साधनीयः भवति तदा तस्य कृते काम्यच् नाम्नः कश्चन प्रत्ययः भवति। अप्रत्ययात् इति पुत्रकाम्य धातोः अकार प्रत्ययः भवति, तेन रूपं सिद्ध्यति पुत्रकाम्यः इति। ततः स्त्रीलिङ्गे टाप् प्रत्ययः क्रियते, अजाद्यतश्टाप्, पुत्रकाम्या इति शब्दः भवति। तृतीया विभक्ति तस्य शब्दस्य क्रियते चेत् पुत्रकाम्यया इति रूपं भवति। तदेव अत्र किञ्चित् दत्तं। यदि व्याकरणविषये न अवधेयश्चेत् इदं वाक्यं पश्यन्तु। अथ धुरोवतारानन्तरं पुत्रकाम्यया तौ, साक्षात् अत्र आगच्छन्तु, तौ दंपती, दंपती जाया पति, जाया नाम पत्नी अथवा भार्या, पति नाम भवन्तः जानन्ति एव, हस्बैंड। राजदन्तादिषु, राजदन्तादि कश्चन व्याकरणस्य पुनः एकः भागः अत्र प्रदीयते। तदुच्यते राजदन्त इति कश्चन गणः वर्तते। तस्मिन् गणे एते शब्दाः आगच्छन्ति। जाया शब्दस्य दम् इति निपातनात्, नाम किं, जाया शब्दः यः वर्तते खलु तस्य स्थाने साक्षात् दम् इति आदेशः क्रियते। यदि जाया शब्दं निष्कासयामः तत्र दम् स्थापयामः चेत् रूपं किं भवति, दम्पती। व्याकरणस्य भागः। निपातनं नाम यस्य कृते साक्षात् रूपमेव प्रदीयते। जाया इत्यस्य स्थाने साक्षात् दम्, जायापति, दम्पति, कुत्रचित् जम्पति इति अपि शब्दः आगच्छति, अर्थः समानः। एतत् स्पष्टं। दंपति नाम, say it in English. So Jaya is like dam. I don't understand after that what you said. The rule says that rather than using Jaya, we can even use dam shabda for Jaya. We can even use word jam for Jaya. So it would be three forms: Jayapati, Dampati, Jampati. So whatever you want to use, you can. Meaning would be the same. Husband and wife, wife and husband. Jaya means wife and Pati means husband. So Jayapati, Dampati, Jampati. Anyway. Dampati विधातारम अभ्यर्च्य प्रयतौ, प्रयतौ नाम अत्र पुतौ इति शब्दः दत्तः। तस्मात् पुतः दत्तः पता न जाने। पुतौ इत्यस्य अर्थ भवति पूतः नाम पवित्रः। अस्तु, पवित्रः अर्थः कस्मात् लब्धः मया चिन्तनीयः अयं विषयः। प्रयतौ नाम प्रस्थानं
कुर्वतः इति अर्थः, कृतवन्तौ इति अर्थः। विधातारं ब्रह्माणम् अभ्यर्च, हैविंग वर्शिप्ड ब्रह्मा गुरोः वसिष्ठस्य आश्रमं जग्मतुः इति अग्रिमं भविष्यति। ओके, एतत्तु न आवश्यकं। कुतः अस्ति मान्त्रिकाः तदपि अहं न जाने इति कृत्वा त्यजामि, इदं वाक्यम् अहं त्यजामि। गुरोः So I have a question. हम्म। Vasishtha was there during Rama's time also, and here he's here now also. He's been always. No, he see there would be either he was a Purohita. Vasishtha does not mean only one person. So whoever in their dynasty, whoever is a person appointed as Purohita, he used to get a nama as Vasishtha. That is my understanding. Might be Vasishtha might be like Chiranjeevi, because he was yogi, etc. He might be same person, or there used to be one person, he used to get Vasishtha name. Both way we have to, because we haven't seen it, and we need to ask someone who is apta person. After that I will let you know whether that was the same person or it was a that Padam. Whatever what I have heard, that there used to be person Purohita, Kula Purohita, he used to get a name as Vasishtha. So there might be many Vasishthas. दिलीप के समय में कोई और था, राम के समय में कोई और था, ऐसा भी हो सकता है, नहीं तो सेम पर्सन भी हो सकता है, कुछ परेशानी नहीं वैसे, है ना जी। I think when we have following Pandurang Shastri Athwaleji, when we heard his Vedas and Upanishad Pravachanas, one time he mentioned about this. Okay, what did he say? Like he said, one Rishi, he established the whole parampara, and whoever coming in that parampara, whoever follow and taking part to take the parampara ahead, they also known as that Rishi. Correct, like a Shankaracharya we say, right? Yeah. Even now. Yes. In similar way there might be. Even though Brihaspati we say, right? Brihaspati is a guru's what? देवों के गुरु है वो, है ना? तो वो भी एक नहीं है, बहुत सारे बृहस्पति जी हैं, वैसे ही वशिष्ठ जी होंगे, ऐसी मेरी मतलब ये है धारणा है। ठीक है, ये हो गया। अभी उन्होंने क्या किया, पुत्र प्राप्ति की इच्छा है, इसलिए उन्होंने ब्रह्मा जी की पूजा की। ब्रह्मा जी की क्यों की? क्योंकि ब्रह्मा से ही सब उत्पन्न होता है, इसलिए ब्रह्मा की पूजा की। और कहा गए वो गुरो वशिष्ठस्य आश्रमम जगमतु, क्योंकि यदि कोई भी समस्या राजकुल में होती थी तो पहले वो अपने गुरु को मिलने के लिए, उनसे मंत्रणा लेने के लिए जाते थे। पुरोहित का काम एक तो मंत्रणा देना होता है, मंत्री का अर्थ ही वही होता है। यदि किसी को कोई समस्या है, उनकी समस्या का कुछ हल निकाले अथवा उनके समस्या का समाधान करने के लिए वो तत्पर रहते थे। तो गुरोः वशिष्ठस्य, गुरोः नाम कुलगुरोः, रघुकुलस्य गुरोः वशिष्ठस्य इति। अधुना बहु सम्यक् वर्णनम् अत्र आरप्स्यते। वर्णनम् एवम् अस्ति। अधुना कालिदासः अत्र उपमा अलङ्कारस्य सम्यक्तया उपयोगः करोति। किमस्ति, उभावपि रथे उपविश्य अधुना गच्छन्तौ स्तः, ते उभावपि कीदृशौ दृश्यते, तस्य वर्णनम् अधुना क्रियते। पश्यन्तु, अग्रिमः श्लोकः एवम् अस्ति। स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ, प्रावृषेण्यं पयोवाहं विद्युदैरावता इव, अथवा विद्युदैराविताविव इति। मार्गः कीदृशः, तस्य यस्मिन् रथे तौ उपविष्टौ सः रथः कीदृशः वर्तते, कीदृशं ध्वनिं करोति,
तत्सर्वम् अत्र वर्णीयते। स्निग्धगम्भीरनिर्घोषम्, निर्घोषः, निर्घोषः नाम ध्वनिः। सः तत् स्यन्दनं ध्वनिं करोति। कीदृशं ध्वनिः? उच्यते स्निग्ध गम्भीर। स्निग्ध उच्यते, स्निग्ध इत्यस्य आङ्ग्लभाषायां एतत्तु ट्रान्स्लेशन् किञ्चित् भिन्नं जातं वा? अत्र भिन्नं वर्तते, आनीय स्थापयामि, निमेषमेकं। स्निग्ध now that dhvani which doesn't appear like karkasha dhvani, it should be snigdha. That is the meaning. How Kale's translation goes, chariot wisdom advice. Okay, I will put here. Where were we? स्निग्ध गंभीर निर्घोषम, तत्र निर्घोषम इति अभूत्, निर्घोषम इति भवेत्। स्निग्ध गंभीर निर्घोषम, how that sound was agreeable sound. It was deep, gambhira, but agreeable sound. That way we can say. Ekam syandanam asthitau, where they were sitting. Syandanam, महति स्यन्दने स्थितौ इति श्रीमद् भगवद् गीतायाम् आगच्छति खलु। महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव चैव दिव्यौ शङ्खौ प्रदद्मतुः इति वर्णनं गीतायाम् आगच्छति। अत्र उच्यते तौ आस्थितौ, आस्थितौ उपविष्टौ। कुत्र उपविष्टौ? एकं स्यन्दनम्। अधुना अत्र ग्रामेटिकल पार्ट आल्सो यू हैव टू लुक अपॉन। कारक प्रकरणं पठितम्। आस् धातु यदि भवति तत्र द्वितीया करणीया भवति। आस्ते वैकुण्ठम्, आस्ते वैकुण्ठं शेते। यदि स्मरन्ति सूत्रं श्वः वक्तव्यं, किं सूत्रं भवति? सः वैकुण्ठे तिष्ठति, सः वैकुण्ठम् आस्ते, द्वितीया करणीया भवति। सः पर्यङ्के शेते, सः पर्यङ्के अधिशेते, तत् स्मर्तव्यम्। उदाहरणानि अस्तु। एकं स्यन्दनम् आस्थितौ तौ प्रावृषेण्यं पयोवाहं विद्युत ऐरावतौ इव जग्मतुः। हाउ दे वेंट? सो वेरी नाइस उपमा कालिदास हैज गिवन। स्यन्दनम इज लाइक पयोवाहः। पयोवाहः नाम मेघः। सः मेघः विशिष्टमेघः अत्र निरूपितम्। प्रावृषेण्यं, प्रावृषि नाम वर्षा ऋतु, प्रावृषि नाम वर्षा। वर्षायां जातः पयोवाहः, सः मेघः यः वर्षा ऋतौ उत्पन्नः सः। वर्षा ऋतौ उत्पन्नौ मेघः ध्वनिं करोति, गंभीरः ध्वनिः अपि भवति तथा स्निग्धः अपि भवति। अस्य रथः अपि, दिलीपस्य रथः अपि मेघवत् स्निग्ध गंभीर निर्घोषं करोति इति अर्थः। एका उपमा जाता स्यन्दनस्य नाम रथस्य तथा च पयोवाहः मेघस्य। एका उपमा जाता। अधुना कौ आस्थितौ? सुदक्षिणा च दिलीपश्च। ते उभावपि, तौ उभावपि कीदृशौ दृश्येते? वो दोनों भी कैसे दिख रहे थे? अगली उपमा देते हैं विद्युत ऐरावतौ इव। विद्युत नाम lightning. Sudakshina looks like lightning because she was shining. And Airavatah नाम किम?
क्या बोलते हैं उनको? Elephant. Elephant. Actually, Airavata means clouds also. He is giving, Mallinatha is going to explain Airavata as clouds. Okay. So now Raja Dilipa is looking like cloud along with lightning Sudakshina. तो सुदक्षिणा को लाइटनिंग बोल रहे हैं, और लाइटनिंग हमेशा अकेले नहीं आते, मेघ जहाँ होते हैं वही लाइटनिंग होती है ना। तो बोलते हैं सुदक्षिणा विद्युत है और राजा दिलीप ऐरावत है। अभी ऐरावत के दोनों भी अर्थ ले सकते हम। इंद्र का जो वाहन है शुभ्र ऐरावत, शुभ्र हस्ति तमपि स्वीकर्तुं शक्यते, दिव्य हस्ति ही तथा दिलीपः दृश्यते। पश्यन्तु अधुना स्निग्धः। स्निग्धः नाम किं? मल्लिनाथः वदति मधुरः, स्वीट। गंभीर निर्घोषः, गंभीरः डीप साउंड यस्य भवति तं स्निग्ध गंभीर निर्घोषम्। एतत् विशेषणम् अस्ति। कस्य विशेषणम्? एतादृशं ध्वनि किं करोति अथवा कः करोति? केन क्रियते? रथेन इति कृत्वा रथस्य इदं विशेषणम्। स्निग्ध गंभीर निर्घोषं यत् करोति तत् अस्ति रथं, स्यन्दनम्। एकः एव स्यन्दनः तत्र नीतः दिलीपेन। अधुना अग्रिमः शब्दः वर्तते प्रावृषण्यम्। प्रावृषी भवः। प्रावृषि नाम किं? वर्षा इति अर्थः। वर्षायां भवः प्रावृषण्यः। प्रावृषण्यः इदमपि एकं विशेषणं। कस्य विशेषणं? वर्षायां कः जातः भवति? मेघः, पयोवाहः। तत्र प्रावृषि इति शब्दः भवद्भिः प्रावृषण्यं ण्यम् इति कथं निर्मितम् उच्यते? प्रावृषः एण्यः इति एण्यः प्रत्ययः, तत्र एण्यः प्रत्ययः उपयुज्यते, तेन प्रावृषण्य इति शब्दः निर्मीयते। तं प्रावृषण्यं पयोवाहं नाम मेघं विद्युत् ऐरावतौ इव। रथः अस्ति। कः रथः? मेघः। तस्य उपमा, मेघस्य उपमा रथस्य कृते। विद्युत् ऐरावतौ इव, लाइक विद्युत् एंड ऐरावत, lightning and megha, asthitau, like it, they, what he is imagining, there is a ratha of what? Clouds, right? Clouds. Upon that ratham there is a vidyut and airavata, as they are sitting on that ratha upon that clouds. In the similar way, where is next line? Jagmatuhu. Okay, now we have to take that previous wala. Dilip, Sudakshina Dilipau, Jagmatuhu, they both went. तो अभी एकदम शॉर्ट में मैं हिंदी में बताता हूँ। वो दोनों दिलीप और सुदक्षिणा ऐसे रथ पे बैठे थे जो रथ स्निग्ध और गंभीर ध्वनि कर रहा था। ओके, दिस उपमा इज गिवन टू, ही केम टू नो रिगार्डिंग दिस उपमा लुकिंग एट द क्लाउड्स, एज दो देर आर क्लाउड्स अपॉन विच लाइटनिंग एंड ऐरावत इज सिटिंग। इन द सिमिलर वे हियर दे आर गोइंग। ठीक है, इतना एक्सप्लेन नहीं कर पाया मैं, ऐसा मुझे लग रहा है। जगमतु इति पूर्वेण संबंधः। जगमतु अपने पहले वाला जो वाक्य था उससे संबंधित है। अभी ईरा, ऐरावत शब्द के रिगार्डिंग वो बता रहे हैं। ईरा मतलब पानी, आपः पानी। ईरा भुवाक् सुराप्सु, अप्सु नाम पानी अगेन इति अमरः। ईरावान, ईरावान नाम किम? जिसमें बहुत सारा पानी है, ऐसा कौन होता है? समुद्रः। तत्र भवः ऐरावतः, तस्मिन् समुद्रे जातः, तस्मिन् समुद्रे यः उत्पन्नः अभवत् सः कः? ऐरावतः। पानी से जो उत्पन्न होता है उसको बोलते हैं ऐरावत।
नाम किम्? अभ्रमातङ्गः, शुभ्रमातङ्गः, व्हाइट एलिफेंट नाम इन्द्रस्य वाहनम् इति अर्थः। ऐरावतः अभ्रमातङ्ग ऐरावणाभ्रमुल् वल्लभाः इति अमरः। अधुना अभ्रमातङ्गत्वात्, अभ्रस्थलत्वात्, अभ्ररूपत्वात् इति क्षीरस्वामिः। अयम् ऐरावतः, अस्य रूपम् अभ्रमातङ्गः अयम् अपि अस्य शब्दः वर्तते। अभ्रस्थ अयम् उपरि तिष्ठति इति कृत्वा एतत् सर्वं प्रदीयते। नाम किम्? अयं मेघः इति अर्थः। ऐरावत शब्देन मेघः इति अर्थः स्वीकर्तव्यः इति अस्य अभिप्रायः। अतः एव मेघारोहणं विद्युत् साहचर्यं च घटते। मेघस्य उपरि विद्युत् आरोहणं तत्र किम् उपलक्ष्यते, घटते इति तैः प्रदर्शितम्। किंच ऐरावत साहचर्यात् ऐरावती संज्ञा, और ऐरावत के साहचर्य से, मेघ के साहचर्य से विद्युत को ऐरावती बोलते हैं, है ना। इसलिए यहाँ कौन सा शब्द लेना चाहिए? ऐरावत शब्द से मेघ शब्द लेना चाहिए, ऐसा इनका अभिप्राय है। ऐरावतस्य स्त्री ऐरावती इति क्षीरस्वामी। ठीक है। अंतिमा पंक्ति अस्ति, एकरथारोहणेन अथवा रोहण उक्त्या कार्यसिद्धिबीजं दंपत्योः अत्यंत सौमनस्यं सूचयति। पति पत्नी एकत्र स्तः इति कृत्वा अधुना पुत्र प्राप्तिः अपि भविष्यति, कार्यसिद्धिः अपि भविष्यति इति अर्थः। अत्र किञ्चित् बीजम् अत्र प्रदीयते। एकं श्लोकं कर्तुं शक्नुमः वा? ओके, शीघ्रं समापयामि। मा भूदाश्रमपीडेति परिमेयपुरःसरौ अनुभावविशेषात्तु सेना परिवृता इव। Now while going to the ashrama, he is not going as a king. He just gave up everything and he just took few sevaka, kinkaras. Why? Because he did not wanted to, he do not want to disturb the ashramavasi. That is the meaning. Let's see Anvaya. Ashrama pida ma bhoot. Ashrame अस्मात् पीड़ा मा भूत इति हेतोः परिमेय पुरस्सरः। परिमेय पुरस्सरः एकः शब्दः भवति। परिमेय नाम येषां गणना कर्तुं शक्यते तादृशौ पुरस्सरौ। पुरस्सरौ नाम सेवकौ, जिनकी गणना की जाती है। अंगुली गणनीय कुछ लोग लेके गए वो दिलीप राजा। तो अनुभाव विशेषात् सेना परिवृतौ इव स्थितौ। Even though they were less, but they looked like, he looked like सेना परिवृतः। तो यद्यपि उनकी संख्या बहुत कम थी, लेकिन वो राजा ऐसा प्रतिभासित हो रहा था कि उसके चारों ओर सेना ने उसको आवृत्त किया है। हाँ, किम